मित्राणि नमो नमः। अष्टमी कक्षायाः रुचिरा इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां हार्दं स्वागतम्। अद्य वयम् अष्टमपाठस्य प्रथमं भागं पठामः। पाठस्य नाम अस्ति संसारसागरस्य नायकाः इति। पाठपरिचयः। संसारसागरस्य नायकाः इति पाठः अनुपममिश्रमहोदयस्य कृतेः आज भी खरे हैं तालाब के संसार सागर के नायक इति नाम्नः अध्यायात् गृहीतः अस्ति। अस्मिन् पाठे विलुप्तप्रायः पारम्परिकज्ञानेन कौशलेन शिल्पेन च सम्पन्नस्य गजधरस्य सम्बन्धे चर्चा कृता अस्ति। जलस्य कृते निर्मितानां तडागानां वापीनां च यत् निर्माणं क्रियते तम् एव लेखकः अत्र संसारसागररूपेण चित्रयति। अधुना पाठशीर्षकस्य अर्थम् अवगच्छामः। संसारसागरस्य इत्यत्र संसारसागर इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति। संसाररूपी समुद्रस्य इत्यर्थः। नायकः इत्यत्र नायक इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति। नेता अथवा प्रमुख्यः इत्यर्थः। संसाररूपी सागरस्य नायकः इति शीर्षकार्थः भवति। अधुना वयं पाठवाचनं शृण्मः। के आसन् ते अज्ञातनामानः। शतशः सहस्रशः तडागाः सहसैव शून्यात् न प्रकटीभूताः। इमे एव तडागाः अत्र संसारसागराः इति। एतेषाम् आयोजनस्य नेपथ्ये निर्मापयित्रीणाम् एककं निर्मातॄणां च दशकम् आसीत्। एतत् एककं दशकं च आहत्य शतकं सहस्रं वा रचयतः स्म। परं विगतेषु 200 वर्षेषु नूतनपद्धत्या समाजेन यत्किञ्चित् पठितेन तेन समाजेन एककं दशकं सहस्रकं च इत्येतानि शून्ये एव परिवर्तितानि। अस्य नूतनसमाजस्य मनसि इयमपि जिज्ञासा नैव उद्भूता यत् अस्मात् पूर्वम् एतावतः तडागान् के रचयन्ति स्म। एतादृशानि कार्याणि कर्तुं ज्ञानस्य यो नूतनः प्रविधिः विकसितः तेन प्रविधिनापि पूर्वं सम्पादितम् एतत् कार्यं मापयितुं न केनापि प्रयतितम्। अद्य ये अज्ञातनामानः वर्तन्ते पुरा ते बहुप्रथिताः आसन्। अशेषे हि देशे तडागाः निर्मीयन्ते स्म। निर्मातारोऽपि अशेषे देशे निवसन्ति स्म। गजधरः इति सुन्दरः शब्दः तडागनिर्मातॄणां सादरं स्मरणार्थं राजस्थानस्य केषुचित् भागेषु शब्दोऽयम् अद्यापि प्रचलति। कः गजधरः? यः गजपरिमाणं धारयति स गजधरः। गजपरिमाणम् एव मापनकार्ये उपयुज्यते। समाजे त्रिहस्तपरिमाणात्मिकीं लौहयष्टिं हस्ते गृहीत्वा चलन्तः गजधराः इदानीं शिल्पिरूपेण नैव समादृताः सन्ति। गजधरः यः समाजस्य गाम्भीर्यं मापयेत् इत्यस्मिन् रूपे परिचितः। गजधराः वास्तुकाराः आसन्। कामं
ग्रामीणसमाजो भवतु नागरसमाजो वा, तस्य नवनिर्माणस्य सुरक्षाप्रबन्धनस्य च दायित्वं गजधराः निभालयन्ति स्म। नगरनियोजनात् लघुनिर्माणपर्यन्तं सर्वाणि कार्याणि एतेष्वेव आधृतानि आसन्। ते योजनां प्रस्तुवन्ति स्म, भाविव्ययम् आकलयन्ति स्म, उपकरणभारान् सङ्गृह्णन्ति स्म। प्रतिदाने ते न तद् याचन्ते स्म यद्दातुं तेषां स्वामिनः असमर्थाः भवेयुः। कार्यसमाप्तौ वेतनानि अतिरिच्य गजधरेभ्यः सम्मानमपि प्रदीयते स्म। नमः एतादृशेभ्यः शिल्पिभ्यः। अधुना पाठस्य विवरणं कुर्मः। प्रथमां पङ्क्तिं पश्यन्तु। के आसन् ते अज्ञातनामानः? शतशः सहस्रशः तडागाः सहसैव शून्यात् न प्रकटीभूताः। आदौ शब्दार्थान् जानीमः। के इत्यत्र किम् इति मकारान्तसर्वनामशब्दः, पुल्लिङ्गं, प्रथमा विभक्तिः, बहुवचनं च वर्तते। कौन् इति हिन्द्यर्थः। आसन् इत्यत्र अस् इति धातुः, लङ् लकारः, प्रथमपुरुषः, बहुवचनं च अस्ति। अभवन् इत्यर्थः। थे इति हिन्द्यर्थः। ते इत्यत्र तद् इति दकारान्तसर्वनामशब्दः, प्रथमा विभक्तिः, बहुवचनं च वर्तते। वे इति हिन्द्यर्थः। अज्ञातनामानः इत्यत्र अज्ञातनामन् इति नकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः, बहुवचनं च वर्तते। अपरिचितनामकाः इत्यर्थः। शतशः इति अव्ययपदं वर्तते। शताधिकाः इत्यर्थः। सहस्रशः इति अव्ययपदं वर्तते। सहस्राधिकाः इत्यर्थः। तडागाः इत्यत्र तडाग इति अकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः, बहुवचनं च वर्तते। सरोवराः अथवा जलाशयाः इत्यर्थः। सहसैव इत्यत्र सहसा एव इति विच्छेदः, अव्ययपदं वर्तते। अत्र वृद्धिसन्धिः वर्तते। अकस्मात् इत्यर्थः। शून्यात् इत्यत्र शून्य इति अकारान्तनपुंसकलिङ्गशब्दः, पञ्चमी विभक्तिः, एकवचनं च अस्ति। अर्थात् अभावात्। न इति निषेधार्थकम् अव्ययम् अस्ति। नहि इत्यर्थः। प्रकटीभूताः इत्यत्र प्रकटीभूत इति अकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः, बहुवचनं च अस्ति। समुत्पन्नाः इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन भावम् अवगच्छामः। अज्ञातनामानः अर्थात् अज्ञातनामवन्तः। के अज्ञातनामानः आसन्? ते अज्ञातनामानः आसन्। वाक्ये ते इति सर्वनामपदं केषां कृते प्रयुक्तम्? वाक्ये ते इति सर्वनामपदं तडागनिर्मातॄणां कृते प्रयुक्तम्। के न प्रकटीभूताः? तडागाः न प्रकटीभूताः। कियन्तः तडागाः न प्रकटीभूताः? शतशः सहस्रशः तडागाः न प्रकटीभूताः। शतशः सहस्रशः तडागाः कथं न प्रकटीभूताः? शतशः सहस्रशः तडागाः सहसैव न प्रकटीभूताः। शतशः सहस्रशः तडागाः
सहसैव कस्मात् न प्रकटीभूताः? शतशः सहस्रशः तडागाः सहसैव शून्यात् न प्रकटीभूताः। इमे एव तडागाः अत्र संसारसागराः इति। एतेषाम् आयोजनस्य नेपथ्ये निर्मापयितॄणाम् एककं निर्मातॄणां च दशकम् आसीत्। अस्य वाक्यस्य शब्दार्थान् पश्यन्तु। इमे इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः पुल्लिङ्गं प्रथमा विभक्तिः बहुवचनं च वर्तते। एते इत्यर्थः अर्थात् एतत् तडागाः इति पदस्य विशेषणं वर्तते। तडागाः इत्यत्र तडाग इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनं च अस्ति। सरोवराः अथवा जलाशयाः इत्यर्थः। अत्र इति अव्ययपदम् अर्थात् अस्मिन् पाठे इत्यर्थः। संसारसागराः इत्यत्र संसारसागर इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनं वर्तते। संसाररूपी सागराः इत्यर्थः। एतेषाम् इत्यत्र एतद् इति दकारान्तसर्वनामशब्दः पुल्लिङ्गं षष्ठी विभक्तिः बहुवचनं च वर्तते। अर्थात् तडागानाम्। आयोजनस्य इत्यत्र आयोजन इति अकारान्तनपुंसकलिङ्गशब्दः षष्ठी विभक्तिः एकवचनं च अस्ति। अर्थात् निर्माणस्य अथवा व्यवस्थायाः इत्यर्थः। नेपथ्ये इत्यत्र नेपथ्य इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं च अस्ति। पृष्ठभूमौ इत्यर्थः। निर्मापयितॄणाम् इत्यत्र निर्मापयितृ इति ऋकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनं च अस्ति। निर्माणकारयितॄणाम् इत्यर्थः। बनवाने वालों का इति हिन्द्यर्थः। एककम् इति अव्ययपदं वर्तते। इकाई इति हिन्द्यर्थः। यूनिट् इति आङ्ग्लार्थः। निर्मातॄणाम् इत्यत्र निर्मातृ इति ऋकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनं च वर्तते। निर्माणकर्तॄणाम् इत्यर्थः। बनाने वालों का इति हिन्द्यर्थः। दशकम् इति अव्ययपदं वर्तते। दशजनानां समूहः इत्यर्थः। दहाई इति हिन्द्यर्थः। आसीत् इत्यत्र अस् इति धातुः लङ्लकारः प्रथमपुरुषः एकवचनं च अस्ति। था इति हिन्द्यर्थः। अधुना अस्य भावम् अवगच्छामः। संसारसागराः अर्थात् तडागाः। के संसारसागराः सन्ति? तडागाः संसारसागराः सन्ति। तडागाः कुत्र संसारसागराः सन्ति? तडागाः अत्र अर्थात् अस्मिन् पाठे संसारसागराः सन्ति। अस्मिन् वाक्ये इमे इति सर्वनामपदं केषां कृते प्रयुक्तम्? अस्मिन् वाक्ये इमे इति सर्वनामपदं तडागानां कृते प्रयुक्तम्। केषाम् आयोजनस्य नेपथ्ये एककम् आसीत्? एतेषाम् आयोजनस्य नेपथ्ये एककम् आसीत्। वाक्ये एतेषाम् इति पदं केभ्यः प्रयुक्तम्? वाक्ये एतेषाम् इति पदं तडागेभ्यः प्रयुक्तम्।
तडागानाम् आयोजनस्य नेपथ्ये केषाम् एककम् आसीत्? तडागानाम् आयोजनस्य नेपथ्ये निर्मापयितॄणाम् एककम् आसीत्। तडागानाम् आयोजनस्य नेपथ्ये केषां दशकम् आसीत्? तडागानाम् आयोजनस्य नेपथ्ये निर्मातॄणां दशकम् आसीत्। अग्रिमं वाक्यं पश्यन्तु। एतत् एककं दशकं च आहत्य शतकं सहस्रं वा रचयतः स्म। इदानीम् अस्य वाक्यस्य शब्दार्थान् पश्यामः। एतत् इत्यत्र एतद् इति दकारान्तसर्वनामशब्दः नपुंसकलिङ्गं प्रथमा विभक्तिः एकवचनं च अस्ति। अर्थात् निर्मापयितॄणां निर्मातॄणां च एककं दशकं च इत्यर्थः। आहत्य इत्यत्र आङ् उपसर्गः हन् धातुः लेप् प्रत्ययः च वर्तते। अर्थात् योजयित्वा अथवा मिलित्वा। शतकम् इति अव्ययपदं वर्तते। शतसङ्ख्यात्मकम् इत्यर्थः। सहस्रम् इत्यत्र सहस्र इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति। अर्थात् सहस्रसङ्ख्यात्मकम्। रचयतः इत्यत्र रच् इति धातुः लट् लकारः प्रथमपुरुषः द्विवचनं च वर्तते। निर्माणं कुरुतः इत्यर्थः। स्म इति भूतकालबोधकम् अव्ययं वर्तते। थे इति हिन्द्यर्थः। इदानीं भावम् अवगच्छामः। रचयतः स्म अर्थात् रचनां कुरुतः स्म। के रचयतः स्म? शतकं सहस्रं च रचयतः स्म। के आहत्य शतकं सहस्रं च रचयतः स्म। एककं दशकं च आहत्य शतकं सहस्रं च रचयतः स्म। वाक्ये एतत् इति सर्वनामपदं कयोः कृते प्रयुक्तम्? वाक्ये एतत् इति सर्वनामपदम् एककं दशकं च इति द्वयोः कृते प्रयुक्तम्। वाक्ये रचयतः इति क्रियापदस्य कर्तारौ के स्तः? वाक्ये रचयतः इति क्रियापदस्य कर्तारौ एककं दशकम् इति द्वे स्तः। अधुना अग्रे पश्यन्तु। परं विगतेषु 200 वर्षेषु नूतनपद्धत्या समाजेन यत्किञ्चित् पठितम्। इदानीं शब्दार्थान् पश्यन्तु। परम् इति अव्ययपदं वर्तते। परन्तु इत्यर्थः। विगतेषु इत्यत्र विगत इति अकारान्त नपुंसकलिङ्गशब्दः। सप्तमी विभक्तिः बहुवचनं च अस्ति। गतेषु अथवा व्यतीतेषु इत्यर्थः। 200 वर्षेषु इत्यत्र 200 वर्ष इति अकारान्तनपुंसकलिङ्गशब्दः। सप्तमी विभक्तिः बहुवचनं च अस्ति। 200 इत्यर्थः। नूतनपद्धत्या इत्यत्र नूतनपद्धति इति इकारान्तस्त्रीलिङ्गशब्दः। तृतीया विभक्तिः एकवचनं च अस्ति। अर्थात् नवीनशैल्या इत्यर्थः। समाजेन इत्यत्र समाज इति अकारान्तपुल्लिङ्गशब्दः। तृतीया विभक्तिः एकवचनं च अस्ति। समाजद्वारा इत्यर्थः। यत्किञ्चित् इति अव्ययपदम् अस्ति। अर्थात् यत् किमपि इत्यर्थः। पठितम् इत्यत्र पठ् धातुः क्त प्रत्ययः
पठित इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च वर्तते। अध्ययनं कृतम् अथवा अधीतम् इत्यर्थः। अधुना अस्य वाक्यस्य भावार्थं जानीमः। पठितम् अर्थात् अधीतम्। किं पठितम्? यत्किञ्चित् पठितम्। केन यत्किञ्चित् पठितम्? समाजेन यत्किञ्चित् पठितम्। कया समाजेन यत्किञ्चित् पठितम्? नूतनपद्धत्या समाजेन यत्किञ्चित् पठितम्। कति वर्षेषु नूतनपद्धत्या समाजेन यत्किञ्चित् पठितम्? 200 वर्षेषु नूतनपद्धत्या समाजेन यत्किञ्चित् पठितम्। कीदृशेषु 200 वर्षेषु नूतनपद्धत्या समाजेन यत्किञ्चित् पठितम्? परं विगतेषु 200 वर्षेषु नूतनपद्धत्या समाजेन यत्किञ्चित् पठितम्। पठितेन तेन समाजेन एककं, दशकं, सहस्रकं च इत्येतानि शून्ये एव परिवर्तितानि। वाक्यस्य शब्दार्थान् पश्यन्तु। पठितेन इत्यत्र पठ् धातुः क्तप्रत्ययः पठित इति अकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनं च अस्ति। अधीतेन इत्यर्थः। समाजेन इत्यत्र समाज इति अकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनं च अस्ति। समाजद्वारा इत्यर्थः। सहस्रकम् इत्यत्र सहस्रक इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति। अर्थात् सहस्राधिकम्। एतानि इत्यत्र एतत् सर्वनामशब्दः नपुंसकलिङ्गं प्रथमा विभक्तिः बहुवचनं च अस्ति। अर्थात् एककं, दशकं, सहस्रं च इति। शून्ये इत्यत्र शून्य इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं च अस्ति। अर्थात् रिक्ते अथवा अभावे। परिवर्तितानि इत्यत्र परि उपसर्गः वृत् धातुः क्तप्रत्ययः। परिवर्तित इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनं च अस्ति। अर्थात् विपरीतानि कृतानि अथवा परिवर्तनं कृतम्। अधुना प्रश्नोत्तराणां माध्यमेन भावम् अवगच्छामः। परिवर्तितानि अर्थात् विपरीतानि कृतानि। कानि परिवर्तितानि? एककं, दशकं, सहस्रकं च इत्येतानि परिवर्तितानि। केन एककं, दशकं, सहस्रकं च इत्येतानि परिवर्तितानि? समाजेन एककं, दशकं, सहस्रकं च इत्येतानि परिवर्तितानि। कीदृशेन समाजेन एककं, दशकं, सहस्रकं च इत्येतानि परिवर्तितानि? पठितेन तेन समाजेन एककं, दशकं, सहस्रकं च इत्येतानि परिवर्तितानि। पठितेन तेन समाजेन एककं, दशकं, सहस्रकं च इत्येतानि कस्मिन् परिवर्तितानि? पठितेन तेन समाजेन एककं, दशकं, सहस्रकं च इत्येतानि शून्ये एव परिवर्तितानि। अस्मिन् वाक्ये तेन इति सर्वनामपदं कस्मै प्रयुक्तम्? अस्मिन् वाक्ये तेन इति सर्वनामपदं समाजाय प्रयुक्तम्। अधुना अग्रिमं वाक्यं पश्यन्तु।
अस्य नूतनसमाजस्य मनसि इयमपि जिज्ञासा नैव उद्भूता यद् अस्मात् पूर्वम् एतावतः तडागान् के रचयन्ति स्म। इदानीम् अस्य शब्दार्थान् पश्यामः। अस्य इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः पुल्लिङ्गं षष्ठी विभक्तिः एकवचनं च अस्ति। एतस्य इत्यर्थः। नूतनसमाजस्य इत्यत्र नूतनसमाज इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनं च अस्ति। नवीनसमाजस्य इत्यर्थः। मनसि इत्यत्र मनस् इति सकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं च वर्तते। चित्ते इत्यर्थः। इयम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनं च अस्ति। एषा इत्यर्थः। अपि इति अव्ययपदं वर्तते। भी इति हिन्द्यर्थः। जिज्ञासा अर्थात् ज्ञातुम् इच्छा। न इति निषेधार्थकम् अव्ययम्। नहि इत्यर्थः। एव इति निश्चयार्थकम् अव्ययम्। हि इति हिन्द्यर्थः। उद्भूता इत्यत्र उत् उपसर्गः भू इति धातुः क्त प्रत्ययः। उद्भूता इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। उत्पन्ना अथवा जागरिता इत्यर्थः। अस्मात् पूर्वम् अर्थात् वर्तमानात् पूर्वम् अथवा अतीतकाले। एतावतः इत्यत्र एतावत् इति तकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः बहुवचनं च अस्ति। अर्थात् एतान् संख्यकान्। तडागान् इत्यत्र तडाग इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च अस्ति। सरोवरान् इत्यर्थः। के इत्यत्र किम् इति मकारान्तसर्वनामशब्दः पुल्लिङ्गं प्रथमा विभक्तिः बहुवचनं च अस्ति। अर्थात् के जनाः। रचयन्ति इत्यत्र रच् धातुः लट् लकारः प्रथमपुरुषः बहुवचनम् अस्ति। निर्मापयन्ति अथवा निर्मान्ति इत्यर्थः। स्म इति भूतकालबोधकम् अव्ययपदं वर्तते। इदानीम् अस्य वाक्यस्य भावार्थं जानीमः। न उद्भूता अर्थात् न उत्पन्ना। का न उद्भूता। जिज्ञासा न उद्भूता। का जिज्ञासा न उद्भूता। इयमपि जिज्ञासा न उद्भूता। कुत्र इयमपि जिज्ञासा न उद्भूता। मनसि इयमपि जिज्ञासा न उद्भूता। कस्य मनसि इयमपि जिज्ञासा न उद्भूता। अस्य नूतनसमाजस्य मनसि इयमपि जिज्ञासा न उद्भूता। अस्य नूतनसमाजस्य मनसि का जिज्ञासा न उद्भूता। अस्मात् पूर्वम् एतावतः तडागान् के रचयन्ति स्म इति एषा जिज्ञासा न उद्भूता। वाक्ये इयम् इति पदं कस्याः कृते प्रयुक्तम्। वाक्ये इयम् इति पदं जिज्ञासायाः कृते प्रयुक्तम्। वाक्ये रचयन्ति इति क्रियापदस्य कर्तृपदं किम् अस्ति। वाक्ये रचयन्ति इति क्रियापदस्य कर्तृपदं
के इति अस्ति। प्रियमित्राणि, एतावता अस्माभिः अष्टमपाठस्य प्रथमः भागः पठितः। पाठस्य अग्रिमे भागे पुनः मिलामः। धन्यवादः।